मया गिरिशन्तापिचाकशी यामीशं गिरिशन्तहस्ते विवर्ष्यस्तवे शिवां गिरिकृतां कुरुमाधिकं श्रीपुरुषं जगत् शिवेन वचसा त्वा गिरिशा वदामि यथा न सर्वमि जगदयक्ष्मगं सुमना असत अद्य वोचदधिवक्ता प्रथमो दैव्यो विशत अहितश्चाञ्जं सर्वाश्च यातु धान्यः असो यस्ताम्रो अर्णवुत बभ्रसुमङ्गलः ये चेमागं रुद्रा अभितो दीक्षुश्रिता सत्स्य वैशाखं हेडनीमहे असौर्यो वसर्पति नीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदृशन्नुदहार्यः उदैनं विश्वा भूतानि सादृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सह साक्षाय मेरुषे अतो ये अस्या सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयो रात्रियोज्यां याश्च ते हस्तैषव पराता भगवो वपा अवतत्यदनुस्त्वगं सहस्राक्षं शतेषु ते निसीर्य सल्यानं मुखा शिवो न सुमना भवा धनुकपर्दिनो विसर्जो वानवागं बुत अनेसन्नस्येषव आभुरस्य निषङ्गतिः या ते हेतिर्विदुष्टमहस्ते बभूव ते धनुः तयस्मान् विश्वतस्त्वमयक्ष्मय परिम्भुजा नमस्ते अस्त्वायुधाय नागताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने हरिते धन्वनो हेतिरस्मान् ऋणक्तु विश्वतः अतो दरीषु दिष्टवारे अस्मान् निवेदितम् नमः नमस्ते अस्तु भगवान् विश्वेश्वराय महादेव